ହେମଦତ୍ତା ବାଡ଼ି ନବ। ଆଉ କଣ ନବ? ସେ ମନରେ କରୁଛି। ଧୂପଦାନୀ ନବ? ଠାକୁରଙ୍କ ଇଏ ସବୁ କରିକି ଭିଡ଼ରେ ପଇସା କମେଇବ। ଆଉ ଟିକେ ଘିଅ ଦୀପ କଣ ଗୋଟେ ଦଉନୁ ଯାଇଟା। ସଦା ମଙ୍ଗଳକାଣିଙ୍କ ଗଣେଶ୍ୱରାୟ ଅଭୟପ୍ରଦାୟିନୀ ଧ୍ୟାନ ପୁଷ୍ପं ସମର୍ପୟାମି। କଲଶସ୍ୟ ମୁଖେ ରୁଦ୍ର, କଣ୍ଠେ ବିଷ୍ଣୁ ପ୍ରଗତିତା, ଅଧସ୍ୟୈବ ସ୍ଥିତ ବ୍ରହ୍ମା, ମଧ୍ୟେ ମାତୃ ଗଣାସ୍ତୁତା, କୁଖଜଂ ସାଗରଂ ସପ୍ତ ସପ୍ତ ଦୀପା ସମେଦିନି, ଉଦରେ ସର୍ବତୀର୍ଥାନି ଚିନ୍ତୟିତ୍ୱଂ ପ୍ରଭୁଜଂ ସ୍ଥାଂ ସ୍ଥିଂ ସ୍ଥିର ହବାମ୍। ଓಂ ଗାତ୍ରୈ ଭାରତୀ ଗଙ୍ଗା ଯମୁନାଞ୍ଚ ସରସ୍ୱତୀ ସରୋଜ ଗଣ୍ଡୁକେ ପୁଣ୍ୟା ଶତଗଙ୍ଗା ଯୁଗୋଷୁଭି ଭଗବତୀ ସଭା କାଳୀ ସ୍ୱର୍ଗେ ମନ୍ଦାଗ୍ନି ସଦା ସର୍ବସ୍ୱ ମନୁଷ୍ୟ ଭୃତ୍वा ଭୃଙ୍ଗାରି ସ୍ନାପୟନ୍ତୁ ଦେହम्। ॐ उदिष्टन्तो हुदागणा सर्वेपि भूमिपालिका बुधा नाम विरोधेन पूजाकर्मं समारम्भे अपसर्पं दुते भूता जे भूता भूमि संस्थिता जे भूता विघ्नकर्तार तेन सन्तु शिवाङ्गया राक्षसाश्च पिशाचश्च बेताळश्च सरीसृपा अपसर्पं दुते भूता यावत् पूजा करम्यहं श्रीमन् सत्यनारायण पूजा करम्यहं। ओम श्री गुरुभ्यो नमः। ओम परम गुरुभ्यो नमः। ओम परापर गुरुभ्यो नमः। ओम परमष्टुभ्यो नमः। दक्षिणे गणेशाय नमः। अग्नि दुर्गाय नमः। ऊर्ध्वानंदाय नमः। सामने श्रीमन् सत्यनारायणाय नमः। योगि विद्यानगम्यः वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्या। ॐ तद विष्णुं परं पदं सदा पश्यन्ति सूरयः दिवेवं चखुरादिदं विष्णुं नमो नारायणाय भगवते वासुदेवाय अभयप्रदार्मिन्दे ध्यानपुष्पं समर्पयामि। विष्णुं नमो नारायणाय भगवते वासुदेवाय। ॐ तद विष्णुं परं पदं सदा पश्यन्ति सूरयः दिवेवं चखुरादिदं स्वाहादं विष्णुं नमो नारायणाय भगवते वासुदेवाय। ॐ तद विष्णु परं पदं सदा वसन्ति सूरयः दिवेवं चखुरादिदं स्वाहादं विष्णुं नमो नारायणाय भगवते वासुदेवाय। ॐ तद विष्णु परं पदं सदा वसन्ति सूरयः दिवेवं चखुरादिदं स्वाहादं विष्णुं नमो नारायणाय भगवते वासुदेवाय। ॐ तद विष्णु परं पदं सदा वसन्ति सूरयः दिवेवं चखुरादिदं स्वाहादं विष्णुं नमो नारायणाय भगवते वासुदेवाय। ॐ तद विष्णु परं पदं सदा वसन्ति सूरयः दिवेवं चखुरादिदं स्वाहादं विष्णुं नमो नारायणाय भगवते वासुदेवाय। ॐ तद विष्णु परं पदं सदा वसन्ति सूरयः दिवेवं चखुरादिदं स्वाहादं विष्णुं नमो नारायणाय भगवते वासुदेवाय। ॐ गणनात्वां गणपतिं हवामहि प्रणत्वां गृहपतिं हवामहि निधिनत्वां निधिपतिं हवामहि स्वाहा।